श्रीगणेशाय नमः। श्रीकृष्णचरितं वसुदेवदेवकीनन्द यशोदानन्ददायकं वन्दे योगीश्वरं कृष्णं गीतापीयूषदायकं। कंसकारागृहे जन्म यस्य बाल्यं च गोकुले, द्वारकायां कर्मयोगस्तं कृष्णं प्रणमाम्यहम्। पूतनाधेनुकादीन्यः कंसः प्रेरितराक्षसान्, जघानलीलया वन्दे तमहं यदुनन्दनम्। गोकुलं बाललीलाभिस्तोषयन्तं सुरेश्वरं, रक्षन्तं धेनुपान्धेनुर्नमाम्यच्युतमीश्वरम्। सान्दीपनिं गुरुं भक्त्या यस्तु तोषयदुत्तमः, शिष्योत्तमं तमादर्शं वन्देऽहं भक्तितः सदा। पार्थान्युधिष्ठिरादीन्यः सत्यधर्मपथे स्थितान्, आधारं दत्तवान् तस्मै दीनाधाराय ते नमः। मोहपङ्के निमग्नं तं विषीदन्तं रणेऽर्जुनं, कर्तव्यं योधिदेशस्थं यदुश्रेष्ठं नमाम्यहम्। सतां संरक्षणार्थाय दुष्टान् दण्डयितुं तथा, स्वर्गादवातरद्यो वै तस्मै कृष्णाय ते नमः। शिशुपालजरासन्ध कंसचाणूरमुष्टिकान्, योऽहन्नमामि तं कृष्णं राजनीतिविशारदम्। पाण्डवा रक्षिता येन समाश्वस्ता च द्रौपदी, निहता कौरवास्तस्मै गोविन्दाय नमो नमः। यो वेदोपनिषत्सारं गीताख्यं जगते ददौ, तस्मै पूर्णावताराय श्रीकृष्णाय नमो नमः। शङ्खचक्रगदा पद्मधारिणं श्यामसुन्दरं, श्रीकृष्णं सगुणं द्रष्टुं काङ्क्षन्ते मम मानसम्। विश्वाधारं वासुदेवं सर्वव्यापिनमीश्वरं, सच्चिदानन्दमूर्तित्वां वन्देऽहं सादरं प्रभो। श्रीकृष्णचरितं दिव्यं श्रुत्वा चरति यतस्तथा, सफलं जन्म तस्यास्ति निश्चितात्र मतिर्मम। वसुदेवदेवकीनन्द यशोदानन्ददायकं वन्दे योगीश्वरं कृष्णं गीतापीयूषदायकम्। कंसकारागृहे जन्म यस्य बाल्यं च गोकुले, द्वारकायां कर्मयोगस्तं कृष्णं प्रणमाम्यहम्। पूतनाधेनुकादीन्यः कंसः प्रेरितराक्षसान्, जघानलीलया वन्दे तमहं यदुनन्दनम्। गोकुलं बाललीलाभिस्तोषयन्तं सुरेश्वरं, रक्षन्तं धेनुपान्धेनुर्नमाम्यच्युतमीश्वरम्। सान्दीपनिं गुरुं भक्त्या यस्तु तोषयदुत्तमः, शिष्योत्तमं तमादर्शं वन्देऽहं भक्तितः सदा। पार्थान्युधिष्ठिरादीन्यः सत्यधर्मपथे स्थितान्,
आधारं दत्तवान् तस्मै दीनाधाराय ते नमः। मोहपङ्के निमग्नं तं विषीदन्तं रणेऽर्जुनं कर्तव्यं योधिदेशस्थं यदुश्रेष्ठं नमाम्यहम्। सतां संरक्षणार्थाय दुष्टान् दण्डयितुं तथा स्वर्गादवातरद्यो वै तस्मै कृष्णाय ते नमः। शिशुपालजरासन्ध कंसचाणूरमुष्टिकान् योऽहन्नमामि तं कृष्णं राजनीतिविशारदम्। पाण्डवा रक्षिता येन समाश्वस्ता च द्रौपदी निहता कौरवास्तस्मै गोविन्दाय नमो नमः। यो वेदोपनिषत्सारं गीताख्यं जगते ददौ तस्मै पूर्णावताराय श्रीकृष्णाय नमो नमः। शङ्खचक्रगदा पद्म धारिणं श्यामसुन्दरं श्रीकृष्णं सगुणं द्रष्टुं काङ्क्षन्ते मम मानसम्। विश्वाधारं वासुदेवं सर्वव्यापिनमीश्वरं सच्चिदानन्दमूर्तित्वां वन्देऽहं सादरं प्रभो। श्रीकृष्णचरितं दिव्यं श्रुत्वा चरति यतस्तथा सफलं जन्म तस्यास्ते निश्चितात्र मतिर्मम। वसुदेवदेवकीनन्द यशोदानन्ददायकं वन्दे योगीश्वरं कृष्णं गीतापीयूषदायकम्। कंसकारागृहे जन्म यस्य बाल्यं च गोकुले द्वारकायां कर्मयोगस्तं कृष्णं प्रणमाम्यहम्। पूतनाधेनुकादीन्यः कंसः प्रेरितराक्षसान् जघानलीलया वन्दे तमहं यदुनन्दनम्। गोकुलं बाललीलाभिस्तोषयन्तं सुरेश्वरं रक्षन्तं धेनुपान्धेनुर्नमाम्यच्युतमीश्वरम्। सान्दीपनिं गुरुं भक्त्या यस्तुतोषयदुत्तमः शिष्योत्तमं तमादर्शं वन्देऽहं भक्तितः सदा। पार्थान्युधिष्ठिरादीन्यः सत्यधर्मपथे स्थितान् आधारं दत्तवान् तस्मै दीनाधाराय ते नमः। मोहपङ्के निमग्नं तं विषीदन्तं रणेऽर्जुनं कर्तव्यं योधिदेशस्थं यदुश्रेष्ठं नमाम्यहम्। सतां संरक्षणार्थाय दुष्टान् दण्डयितुं तथा स्वर्गादवातरद्यो वै तस्मै कृष्णाय ते नमः। शिशुपालजरासन्ध कंसचाणूरमुष्टिकान् योऽहन्नमामि तं कृष्णं राजनीतिविशारदम्। पाण्डवा रक्षिता येन समाश्वस्ता च द्रौपदी निहता कौरवास्तस्मै गोविन्दाय नमो नमः। यो वेदोपनिषत्सारं गीताख्यं जगते ददौ तस्मै पूर्णावताराय श्रीकृष्णाय नमो नमः। शङ्खचक्रगदा पद्म
धारिणं श्यामसुन्दरम् श्रीकृष्णं सगुणं द्रष्टुं काङ्क्षन्ते मम मानसम् विश्वाधारं वासुदेवं सर्वव्यापिनमीश्वरं सच्चिदानन्दमूर्तित्वां वन्देऽहं सादरं प्रभो श्रीकृष्णचरितं दिव्यं श्रुत्वा चरति यतस्तथा सफलं जन्म तस्यास्ति निश्चितात्र मतिर्मम वसुदेवदेवकीनन्द यशोदानन्ददायकं वन्दे योगीश्वरं कृष्णं गीतापीयूषदायकम् कंसकारागृहे जन्म यस्य बाल्यं च गोकुले द्वारकायां कर्मयोगस्तं कृष्णं प्रणमाम्यहम् पूतनाधेनुकादीन्यः कंसः प्रेरितराक्षसान् जघानलीलया वन्दे तमहं यदुनन्दनम् गोकुलं बाललीलाभिस्तोषयन्तं सुरेश्वरं रक्षन्तं धेनुपान्धेनुर्नमाम्यच्युतमीश्वरम् सान्दीपनिं गुरुं भक्त्या यस्तु तोषयदुत्तमः शिष्योत्तमं तमादर्शं वन्देऽहं भक्तितः सदा पार्थान्युधिष्ठिरादीन्यः सत्यधर्मपथे स्थितान् आधारं दत्तवान् तस्मै दीनाधाराय ते नमः मोहपङ्के निमग्नं तं विषीदन्तं रणेऽर्जुनं कर्तव्यं योधिदेशस्थं यदुश्रेष्ठं नमाम्यहम् सतां संरक्षणार्थाय दुष्टान् दण्डयितुं तथा स्वर्गादवातरद्यो वै तस्मै कृष्णाय ते नमः शिशुपालजरासन्ध कंसचाणूरमुष्टिकान् योऽहन्नमामि तं कृष्णं राजनीतिविशारदम् पाण्डवा रक्षिता येन समाश्वस्ता च द्रौपदी निहता कौरवास्तस्मै गोविन्दाय नमो नमः यो वेदोपनिषत्सारं गीताख्यं जगते ददौ तस्मै पूर्णावताराय श्रीकृष्णाय नमो नमः शङ्खचक्रगदा पद्म धारिणं श्यामसुन्दरं श्रीकृष्णं सगुणं द्रष्टुं काङ्क्षन्ते मम मानसम् विश्वाधारं वासुदेवं सर्वव्यापिनमीश्वरं सच्चिदानन्दमूर्तित्वां वन्देऽहं सादरं प्रभो श्रीकृष्णचरितं दिव्यं श्रुत्वा चरति यतस्तथा सफलं जन्म तस्यास्ति निश्चितात्र मतिर्मम वसुदेवदेवकीनन्द यशोदानन्ददायकं वन्दे योगीश्वरं कृष्णं गीतापीयूषदायकम् कंसकारागृहे जन्म यस्य बाल्यं च गोकुले द्वारकायां कर्मयोगस्तं कृष्णं प्रणमाम्यहम् पूतनाधेनुकादीन्यः कंसः प्रेरितराक्षसान् जघानलीलया वन्दे तमहं यदुनन्दनम्
गोकुलं बाललीलाभिस्तोषयन्तं सुरेश्वरं रक्षन्तं धेनुपान्धेनुर्नमाम्यच्युतमीश्वरम् सान्दीपनिं गुरुं भक्त्या यस्तु तोषयदुत्तमः शिष्योत्तमं तमादर्शं वन्देऽहं भक्तितः सदा पार्थान्युधिष्ठिरादीन्यः सत्यधर्मपथे स्थितान् आधारं दत्तवान् तस्मै दीनाधाराय ते नमः मोहपङ्के निमग्नं तं विषीदन्तं रणेऽर्जुनं कर्तव्यं योधिदेशस्थं यदुश्रेष्ठं नमाम्यहं सतां संरक्षणार्थाय दुष्टान् दण्डयितुं तथा स्वर्गादवातरद्यो वै तस्मै कृष्णाय ते नमः शिशुपालजरासन्ध कंसचाणूरमुष्टिकान् योऽहन्नमामि तं कृष्णं राजनीतिविशारदं पाण्डवा रक्षिता येन समाश्वस्ता च द्रौपदी निहता कौरवास्तस्मै गोविन्दाय नमो नमः यो वेदोपनिषत्सारं गीताख्यं जगते ददौ तस्मै पूर्णावताराय श्रीकृष्णाय नमो नमः शङ्खचक्रगदा पद्म धारिणं श्यामसुन्दरं श्रीकृष्णं सगुणं द्रष्टुं काङ्क्षन्ते मम मानसम् विश्वाधारं वासुदेवं सर्वव्यापिनमीश्वरं सच्चिदानन्दमूर्तित्वां वन्देऽहं सादरं प्रभो श्रीकृष्णचरितं दिव्यं श्रुत्वा चरति यतस्तथा सफलं जन्म तस्यास्ते निश्चितात्र मतिर्मम वसुदेवदेवकीनन्द यशोदानन्ददायकं वन्दे योगीश्वरं कृष्णं गीतापीयूषदायकं कंसकारागृहे जन्म यस्य बाल्यं च गोकुले द्वारकायां कर्मयोगस्तं कृष्णं प्रणमाम्यहम् पूतनाधेनुकादीन्यः कंसः प्रेरितराक्षसान् जघानलीलया वन्दे तमहं यदुनन्दनम् गोकुलं बाललीलाभिस्तोषयन्तं सुरेश्वरं रक्षन्तं धेनुपान्धेनुर्नमाम्यच्युतमीश्वरम् सान्दीपनिं गुरुं भक्त्या यस्तु तोषयदुत्तमः शिष्योत्तमं तमादर्शं वन्देऽहं भक्तितः सदा पार्थान्युधिष्ठिरादीन्यः सत्यधर्मपथे स्थितान् आधारं दत्तवान् तस्मै दीनाधाराय ते नमः मोहपङ्के निमग्नं तं विषीदन्तं रणेऽर्जुनं कर्तव्यं योधिदेशस्थं यदुश्रेष्ठं नमाम्यहं सतां संरक्षणार्थाय दुष्टान् दण्डयितुं तथा स्वर्गादवातरद्यो वै तस्मै कृष्णाय ते नमः शिशुपालजरासन्ध कंसचाणूरमुष्टिकान् योऽहन्नमामि तं कृष्णं
राजनीतिविशारदम् पाण्डवा रक्षिता येन समाश्वस्ता च द्रौपदी निहता कौरवास्तस्मै गोविन्दाय नमो नमः। यो वेदोपनिषत्सारं गीताख्यं जगते ददौ तस्मै पूर्णावताराय श्रीकृष्णाय नमो नमः। शङ्खचक्रगदा पद्म धारिणं श्यामसुन्दरं श्रीकृष्णं सगुणं द्रष्टुं काङ्क्षन्ते मम मानसम्। विश्वाधारं वासुदेवं सर्वव्यापिनमीश्वरं सच्चिदानन्दमूर्तित्वां वन्देऽहं सादरं प्रभो। श्रीकृष्णचरितं दिव्यं श्रुत्वा चरति यतस्तथा सफलं जन्म तस्यास्ति निश्चितात्र मतिर्मम।